श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताय भक्तास्नापर्युपासते ये च प्रचरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशितमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयो मे ताः ते मे युक्ततमा मताः। एतवच्चरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र चिन्त्यं च कूटस्थमजलरन्ध्रं सन्नियन्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राणुवन्ति मामेवं सर्वभूतहिते रताः। शोधिकतरश्चेषा अव्यक्तासक्तचेतसम् अव्यक्ताहिततिर्दुष्टं देहवर्भिरवाप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्यमपराः अनन्येन योगेन मां ध्यायस्वभासते। तेषामहं समुद्धर्ता बुद्धिसंसाधसागरात् भवान् मिलचिरात् पार्थ मय्यावेशितचेतसा मय्येवनाधत्स्व मयि बुद्धिं वेशय निवशिष्यसि मय्येवम् अतः कूटं न सञ्जयः।